ખબરોમાં બન્યા રહેવા માટે બેલ આઇકોન દબાવો અને એબીપી અસ્મિતાને સબસ્ક્રાઇબ કરો। भारत के नए संसद भवन का शिलान्यास करेंगे। हमारी संस्कृति, हमारी पहचान। नादस्वरम और दोलू वाद्य यंत्रों द्वारा मंगल ध्वनि से प्रधानमंत्री जी का अभिनंदन। विधिवत भूमि पूजन के लिए बहुत ही सुंदर मंडप सजाया गया है। प्रधानमंत्री जी भूमि पूजन में भाग लेंगे, नए संसद भवन की आधारशिला रखेंगे, शिला पट्टिका का अनावरण करेंगे और फिर इस ऐतिहासिक अवसर पर उनका संबोधन भी होगा। भारत की परंपरा है शुभ कार्य का आरंभ रिद्धि सिद्धि के दाता गणेश वंदना से होता है। संकल्प की सिद्धि के लिए सभी देवताओं से प्रार्थना की जाएगी। सर्वधर्म प्रार्थना के लिए इस अवसर पर सभी धर्म गुरुओं की गरिमामयी उपस्थिति भी है। शांति शांति है। हस्तौ प्रक्षाल्य सभी धर्म गुरुओं की गरिमामयी उपस्थिति भी है। शांति शांति है। हस्तौ प्रक्षाल्य रक्षा रक्षा अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरः शुचिः पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो येन बद्धो केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीमहागणपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शचीपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः सीतारामाभ्यां नमः दुर्गायै नमः गणपतये नमः क्षेत्रपालाय नमः वास्तुपुरुषाय नमः मातृभ्यो नमः पितृभ्यो नमः गुरुभ्यो नमः आचार्येभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो महाजनेभ्यो नमः करिष्यमाणस्य कर्मणः आरम्भमुहूर्तः सुमुहूर्तोऽस्त्वित्यनुगृह्णन्तु सुमुहूर्तोऽस्तु तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते ह्रियुगं स्मरामि ध्रुवं ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् तीक्ष्णदंष्ट्रमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि भैरवाय नमः। अभी इदानीं संकल्पः पुष्पाक्षतान् गृहीत्वा शुभतिथौ अमुकगोत्रः नरेन्द्र दामोदर दास मोदी नाम अहम् एतद्देश प्रतिनिधिभूतः एतद्देशवासिनां सर्वेषां सज्जनानां योगक्षेमार्थं राष्ट्रविरोधिनां निबर्हणद्वारा जनानां चित्तशान्ति चित्तस्थैर्य संतोषादि अभिवृद्ध्यर्थं एतद्देश
వాసినాం పరస్పర విద్వేష, పరస్పర నిందా, పరస్పర హింసాదీనాం నివృత్త్యర్థం పరస్పర సౌమనస్య సిద్ధ్యర్థం ఏతద్దేశ పరిపాలన సమయే ముఖ్యామాత్య మహోదయేన అన్యైః సచివాదిభిశ్చ యోగ్య నిర్ణయ స్వీకరణాది ద్వారా ఏతద్దేశ అభివృద్ధ్యర్థం ఏతద్రాష్ట్ర పరిపాలనాంగభూత కార్యాలయ భవన నిర్మాణ కార్యస్య నిర్విఘ్నేన పరిసమాప్త్యర్థం ఆదిత్యాదీనాం నవానాం గ్రహాణాం అనుకూలతా సిద్ధ్యర్థం నవగ్రహ ప్రార్థనం భూదేవతా ప్రార్థనం అనంత కూర్మ వరాహ దేవతా ప్రార్థనం ఇంద్రాది దిక్పాలక దేవతా ప్రార్థనం సంకల్పిత సకల కార్యస్య నిర్విఘ్నతా సిద్ధ్యర్థం మహాగణపతి ప్రార్థనా పురస్సరం సంసద్భవన నిర్మాణాంగత్వేన ఆధారశిలాస్థాపన పూజనాఖ్యం కర్మ కరిష్యే. ముదైతి సర్వం తత్సుప్తస్య తథైవేతి దూరంగమం జ్యోతిషాం జ్యోతిరేకం తన్మే మనః శివ సంకల్పమస్తు. నమో గురుభ్యో గురుపాదుకాభ్యో నమః పరేభ్యః పరపాదుకాభ్యః ఆచార్య సిద్ధేశ్వర పాదుకాభ్యో నమోస్తు లక్ష్మీపతి పాదుకాభ్యః శ్రీ సద్గురు చరణారవిందాభ్యాం నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపః ధూమకేతుర్గణాధ్యక్షః ఫాలచంద్రో గజాననః. ద్వాదశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. అభీప్సితార్థ సిద్ధ్యర్థం పూజితో యస్సురైరపి సర్వవిఘ్నచ్ఛిదే తస్మై గణాధిపతయే నమః. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం. జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృణ్వన్నోతిభిः సీద సాదనం. నమో వ్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే అస్తు లంబోదరాయైకదంతాయ విఘ్ననాశినే శివసుతాయ శ్రీవరదమూర్తయే నమః. నమః వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. శ్రీ మహాగణపతయే నమః. सर्वोपचारार्थे गंधाक्षतपत्र पुष्पाणि समर्पयामि. क्षेत्रस्य पतिना वयगं हित. अभी नया संसद भवन के निर्माण हेतु सभी कार्य निर्विघ्न से संपन्न हो, इसलिए भगवान गणेश जी का सबसे पहले प्रार्थना की गई है. सुबह से हमने पूजा सब कुछ किया हुआ था. अब इसके उपरांत क्षेत्रपाल की प्रार्थना करके उसके बाद भूमाता की प्रार्थना करेंगे. उसके उपरांत अनंत रूपी आदिशेष की पूजा करेंगे. तदुपरांत कूर्म और वराह रूपी भगवान विष्णु की प्रार्थना करेंगे. नवग्रह की प्रार्थना करके नवरत्न से भरा आधारशिला की स्थापना की जाएगी. उसके बाद में नवधान्य नवरत्न और पंचधातु से भरा हुआ कलश की स्थापना होंगे. उसके बाद शंकु स्थापना किया जाएगा. सबसे अंतिम में आधारशिला सबसे प्रमुख शिलान्यास भी किया जाएगा. अभी क्षेत्रपाल की प्रार्थना करेंगे. क्षेत्रस्य पतिना भयगुं हितेन भजयामसि. गामश्वं पोषयित्वा सनो मृडाति दृशे. क्षेत्रपालाय नमः. सूर्यशौर्यमथेन्दुरिन्द्र पदवीं सन्मङ्गलं मङ्गलः. सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः शुभं शंशनिः. राहुर्बाहुबलं करोतु विपुलं केतुः कुलस्योन्नतिम्. नित्यं प्रीतिकरा भवन्तु सततं सर्वेऽनुकूलाग्रहाः. आरोग्यं पद्मबन्धुर्वितरतु नितरां सम्पदं शीतरश्मिः.
भूलाभम् भूमिपुत्रः सकलगुणयुताम् वाग्विभूतिम् च सौम्यः सौभाग्यम् देवमन्त्रे रिपुभयशमनम् भार्गवः शौर्यमार्किः दीर्घायुः सैंहिकेयो विपुलतरयशः केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभम् मेस्तु ग्रहाः कुर्वन्तु मङ्गलम् नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्यादिनवग्रहेभ्यो नमः इन्द्राद्यष्टदिक्पालकेभ्यो नमः श्यामाम् विचित्राम् शुकरत्नभूषणाम् पद्मासनाम् तुङ्गपयोधरानताम् इन्दीवरे द्वे नवशालिमञ्जरीम् शुकम् दधानाम् वसुधाभजामहे वराङ्कुशौ पाशमभीतिमुद्राम् करैर्वहन्तीम् कमलासनस्थाम् बालार्ककोटिप्रतिभाम् त्रिनेत्राम् भजेऽहमम्बाम् जगदीश्वरीम् ताम् महेद्यौः पृथिवी च न इमम् यज्ञम् मिमिक्षताम् पिप्रतान्नो भरीमभिः धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् भूदेव्यै नमः सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि खननार्थमनुज्ञाम् देहि ॐ ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोरतरतनुरूप चट चट प्रचट प्रचट कह कह वम वम बन्ध बन्ध घातय घातय हुंफट श्लीं पशु हुंफट पुष्पाक्षतान् गृहीत्वा अनन्तः सर्वनागानामधिपो विश्वपालनः सहस्रफणसंयुक्तः करोतु मम मङ्गलम् नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः अनन्ताय नमः निजपृष्ठपरिश्रान्तमन्तरग्रावकोटिभिः कण्डोतिसुखसुप्ताय नमः कूर्माय विष्णवे इदम् विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे कूर्मरूपिणे विष्णवे नमः आस्ते मुक्ता सकलवत्सलापि वसुन्धरा यस्य दंष्ट्रान्तरे तस्मै नमः क्रोडाय विष्णवे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् वराहरूपिणे श्रीविष्णवे नमः सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि आदित्यादिनवग्रहाः शुभकरा मेषादयो राशयः नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्धारुसवस्तथैव दिवसा सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनम् कुर्यात् मङ्गलम् आधारशिलास्थापनलग्नकाले नवग्रहाः सुप्रीताः सुप्रसन्नावरदा भवन्तु सुमुहूर्तः सावधानाः सुलग्नाः सावधानाः तदेव लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव विद्याबलम् दैवपदम् तदेव लक्ष्मीपते तेऽङ्घ्रियुगम् स्मरामि ध्रुवाद्यौर्ध्रुवा पृथिवी ध्रुवासः पर्वता इमे ध्रुवम् विश्वमिदम् जगद्ध्रुवो राजा विशामयम् ध्रुवम् ते राजा वरुणो ध्रुवम् देवो बृहस्पतिः ध्रुवम् त इन्द्रश्चाग्निश्च राष्ट्रम् धारयताम् ध्रुवम् गृह वै प्रतिष्ठा सूक्तम् तत्प्रतिष्ठिततमया वाचा स्तव्यम् तस्माद्यद्यपि दूर इव पशून् लभते गृहामेवैनानादिगमिषति गृहा हि पशूनाम् प्रतिष्ठा प्रतिष्ठा
नरिय प्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जनिष्यमाणाञ्च अमृते सत्ये प्रतिष्ठिता आधारशिलास्थापन मुहूर्तः सुमुहूर्तोऽस्मित्यनुगृह्णन्तु सुमुहूर्त ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि पर्वत इवाविचाचलिः इन्द्र इवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारया अभितिष्ठ पृतन्यतः अधरे सन्तु शत्रवः इंद्र इव वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इंद्र एणमदीधरत ध्रुवम् ध्रुवेण हविषा तस्मै देवाधिब्रवन् अयम् च ब्रह्मणस्पतिः शङ्कुस्थापन मुहूर्तः सुमुहूर्तोऽस्त्वित्यनुगृह्णन्तु शङ्कुस्थापन मुहूर्तः सुमुहूर्तो अस्तु